अद्य अहमदाबादनगरस्य नरेन्द्रमोदी क्रीडाङ्गणे क्रिकेट् क्रीडायाः एकदिवसीय विश्वचषक प्रतियोगितायाः निर्णायके अन्तिमे च द्वन्द्वे भारत ऑस्ट्रेलिया दलयोः मध्ये वैजयन्त्यवाप्त्यर्थं स्यात् प्रबलः रोमाञ्चकः च संघर्षः। प्रधानमन्त्री नरेन्द्रमोदी अपि तत्र स्यात् उपस्थितः। राजस्थान विधानसभा संबद्धं निर्वाचनपरम् अभियानं चरमस्तरे। प्रधानमन्त्री नरेन्द्रमोदी अद्य राजस्थानस्य चूरु झुंझुनू जनपदयोः सम्बोधयेत् निर्वाचन जनसभाद्वयम्। भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा इत्यसौ तेलंगाना राज्ये निर्वाचन प्रचारार्थं स्यात् सज्जः अद्य। अतः कांग्रेस सहितानि सर्वाणि एव राजनीतिदलानि अपि प्रचाराभियाने पूर्णशक्तिं संयोजयन्ति। राजधान्यां दिल्ल्यां वायुगुणवत्तायां किञ्चित् परिष्कारः। ग्रेप् इत्यस्य चतुर्थचरणपराः नियमाः अपसारितं गताः। श्वः आरभ्य सर्वे विद्यालयाः भवेयुः उद्घाटिताः। परम् आगामिनम् एकसप्ताहं यावत् विद्यालयेषु सभा क्रीडा बहिस्तक्रियाकलापेषु भवेत् प्रतिबन्धमात्रम्। दिल्ल्याः प्रगतिमैदानस्थले आयोज्यमानं भारतान्ताराष्ट्रियव्यापारमेलकम् अद्य प्रभृति सामान्यजनेभ्यः भवेत् समुद्घाटितम्। नवंबर मासस्य 27तमं दिनाङ्कं यावत् जनाः अस्य अन्ताराष्ट्रियमेलकस्य आनन्दं शक्नुवन्ति लब्धुम्। आस्थायाः सूर्यषष्ठी महापर्वणः तृतीये दिवसे अद्य अखिले अपि देशे भक्तिभृतं वातावरणं वीक्ष्यमाणम्। अद्य सूर्यास्तसमये अर्घ्यं प्रदीयेत भगवते भुवनभास्कराय। अथ अद्य विश्व शौचालय दिवसः। त्वरितपरिवर्तनम् इति विषयः ऐषमः स्वच्छतां स्वास्थ्यं च प्रति अधिकं कुर्यात् जागरूकताम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः आह्वानात् परं देशे महत् परिवर्तनमस्ति नूनम् अनुभूयमानम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। अन्ताराष्ट्रिय क्रिकेट् परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः निर्णायकः अन्तिमः च संघट्टः भारतस्य ऑस्ट्रेलिया देशस्य च मध्ये अद्य द्विप्रहरे भारतीयसमये 2:00 आरब्धः भवेत्। एषः विशेषसंघट्टः अहमदाबादनगरस्य नरेन्द्रमोदी क्रीडाङ्गणे द्वयोः दलयोः मध्ये प्रबलस्य रोमाञ्चकस्य संघर्षस्य च साक्षित्वं भजेत इति अनुमीयमानम्। भारतं तावत् चतुर्थवारं विश्वचषक प्रतियोगितायाः निर्णायकस्पर्धायां क्रीडेत्। अपरत्र ऑस्ट्रेलिया दलम् अष्टमवारं विश्वचषक प्रतियोगितायाः निर्णायकस्पर्धायां खेलेत्। 20 वर्षाणाम् अनन्तरं वस्तुतः विश्वचषक प्रतियोगितायाः अन्तिमस्पर्धायां एतयोः दलयोः मध्ये संघट्टः अस्ति जायमानः। प्रतीक्षितायाः स्पर्धायाः एतस्याः पूर्वं वायुसेनायाः सूर्यकिरणवायुदलं तत्र क्रीडाङ्गणस्य उपरि वायवीयप्रदर्शनं विधातुं सज्जमस्ति। प्रधानमन्त्री नरेन्द्रमोदी, ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्री रिचर्ड मार्शल अथ अन्ये बहवः प्रतिष्ठिताः जनाः अद्य क्रीडाङ्गणे क्रीडां द्रष्टुम् आयान्ति। अत एव तत्र सुरक्षाव्यवस्थाः अतीव उत्तमस्थित्यां दरीदृश्यमानाः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायाम् अन्तर्जालाधृतं G20 इत्यस्य समूहस्य देशानां नेतॄणां शिखरसम्मेलनं नवंबर मासस्य 22तमे दिनाङ्के आयोज्येत। अत्र सम्मेलने सहभागितां समाचरितुं G20 सदस्यदेशानां नेतारः, अफ्रीकासङ्घीयाध्यक्षः अथ नवातिथिदेशैः सममेव 11 अन्ताराष्ट्रियसङ्घटनानां प्रमुखाः अपि आमन्त्रिताः सन्ति। एतत् अन्तर्जालाधृतं शिखरसम्मेलनं नवदिल्ली घोषणापत्रस्य कार्यान्वयनाय सञ्जातायाः प्रगतेः समीक्षावसरं प्रापयेत्। सहैव एतत् सम्मेलनं महत्त्वपूर्णेषु वैश्विकप्रकरणेषु विचारार्थं बृहत्तमः मञ्चः अपि भवेत्। अवधेयास्पदमस्ति एतत् यत् भारतस्य G20 समूहस्य अध्यक्षता नवंबर मासस्य 30तमे दिनाङ्के समाप्यते इति। तेलंगाना राज्ये विधानसभा निर्वाचनार्थं प्रचारकार्यं तीव्रीभूतम्।
सर्वे अपि दलप्रमुखाः प्रचारकार्ये संलग्नाः सन्ति। भाजपापक्षतः राष्ट्रीयाध्यक्षः JP नड्डा तेलंगानाराज्ये अनेकेषु स्थलेषु प्रचारं कुर्यात्। JP नड्डा तेलंगानाराज्यस्य नारायणपते रंगारेड्डी इत्यत्र जनसभाः सम्बोधयेत्। तत्रैव सायं मेदचल मल्काजगिरी क्षेत्रे मार्गयात्रायाम् असौ सम्मिलितः भवेत्। तत्रैव कांग्रेस पक्षतः राहुलः गान्धी निर्वाचनप्रचारं करोति। तत्रैव BRS दलपक्षतः मुख्यमंत्री KCR इत्येतं समेत्य दिग्गजनेतारः अन्ये अपि अनेके विभिन्नक्षेत्रेषु जनसभाः समाचरन्ति। दिल्ल्याः वायुगुणवत्तायां परिष्कारानन्तरं किं वा अतिगम्भीरश्रेणीतः बहिरागमनात् परं ग्रेडेड रेस्पॉन्स एक्शन प्लान इत्यस्य चतुर्थचरणस्य प्रतिबन्धाः अपसारिताः। अधुना चतुर्थचरणस्य सर्वे अपि प्रतिबन्धाः अपसारिताः सन्ति, येन अनेकाः गतिविधयः पुनः आरप्स्यन्ते। ध्येयास्पदमस्ति यत् दिल्ली प्रशासनेन नवम्बर मासस्य 20 दिनाङ्के अर्थात् सोमवासरे दिल्ल्याः सर्वे अपि विद्यालयाः उद्घाट्यन्ते। केन्द्रीय मंत्री किरेन रिजिजू इत्यसौ शनिवासरे मालदीवस्य नूतन राष्ट्रपतिं डॉक्टर मोहम्मद मोइज्जू इत्येतं मिलितवान्। तत्र द्विपक्षगतसम्बन्धान् दृढयितुं प्रतिबद्धतां भारतीयाम् असौ ख्यापितवान्। उपवेशने मालदीवदेशे भारतद्वारा समर्थितासु विभिन्नपरियोजनासु चर्चा जाता। विशेषेण लम्बितप्रकरणानि तयोः मध्ये चर्चितानि। ग्रेटर माले इति सम्पर्कयोजनार्थम् अधिकतीव्रगतेः आवश्यकता अस्ति इत्यपि असौ सबलं ख्यापितवान्। मालदीवस्य राष्ट्रपतिः मोहम्मद मोइज्जूः मालदीवे भारतस्य मानवीय प्रयासान् श्लाघितवान्। केन्द्रीय पृथ्वी विज्ञान मंत्री किरेन रिजिजू इत्येतेन सह उपवेशनावधौ डॉक्टर मोइज्जूः आपत्कालिकचिकित्साक्रमे उदग्रविमानसम्बद्धां महत्त्वपूर्णभूमिकाम् अपि बहु प्रशंसितवान्। दिल्ल्यां प्रगतिमैदानस्थिते भारतमण्डपम् इत्यत्र 14 दिनाङ्कात् 27 यावत् अन्ताराष्ट्रियव्यापारमेलकस्य आयोजनं जायते। एतस्मिन् व्यापारमेलके अद्य आरभ्य नवम्बर मासस्य 27 दिनाङ्कं यावत् सामान्यजनेभ्यः प्रवेशः आरप्स्यते। साम्प्रतं मेलकस्य 42तमं संस्करणम् आयोज्यते, यस्य विषयः अस्ति वसुधैव कुटुम्बकम् इति। मेलके 13 देशेभ्यः 25 राज्येभ्यः देशविदेशेभ्यः च 3,500 प्रदर्शकाः भागग्रहणं कुर्वन्ति। मेलकस्य चिटिका अन्तर्जालमाध्यमेन अथ च दिल्ल्याः 55 मेट्रो स्थानकेषु उपलब्धा अस्ति। भारतस्य पूर्वप्रधानमन्त्रिणः प्रथमा च महिला प्रधानमन्त्रिणः इंदिरा गान्धेः अद्य जन्मजयन्ती अस्ति। 17-19-शततमाब्दस्य नवम्बर मासस्य 19 दिनाङ्के इलाहाबादे तात्कालिके इंदिरा गान्धी जन्म अलभत्। 38-19-शततमे वर्षे सा औपचारिकरूपेण भारतीय राष्ट्रीय कांग्रेस दले सम्मिलिता अभवत्। पंडित नेहरू इत्येतस्मात् परम् इंदिरा पितुः राजनीतिकरिक्थं निभालितवती। देशस्य च प्रथम महिला प्रधानमन्त्री असौ संवृत्ता। पश्चिम बंगाल राज्यस्य भाजपा इत्येतद्दलीयः सह प्रभारी अमित मालवीयः ममता प्रशासनं प्रहरन् अवदत् यत् ममता बनर्जी इत्येतया भारतीय दलस्य युतकवर्णस्य चिन्तायाः स्थाने पश्चिम बंगालस्य ध्वस्तशासनस्य जीर्णस्वास्थ्यसेवा मूलसंरचनायाः च चिन्ता कुर्यात् इति। असौ राज्यस्य चिकित्सागताधारभूतसंरचनायाः विषये प्रश्नान् विहितवान् यत् 29-वर्षदेशीया ऊढा ममानी रॉय इत्यसौ ज्वरेण पीडिता आसीत्। ततः परं खट्वायाम् आनीता अपि सा समीपस्थे चिकित्सालये प्राप्तेः पूर्वमेव मार्गे मृता जाता इति धिक्। मालदानगरस्य बामनगोला क्षेत्रीयमार्गस्य एतावता दुर्गतिः अस्ति यत् लघुयानानां चिकित्सायानादीनां वा आगमनं तत्र दुःशकम्। अमित मालवीयः अवदत् यत् एतत् कियत् भयावहम् इति ज्ञातुं केवलं मालदानगरस्य प्राशासनिकचिकित्सालयस्थितिः एव द्रष्टव्या। ममता बनर्जी इत्येतया तावत् केसरवर्णस्य चिन्तां विहाय पश्चिम बंगालस्य जनेभ्यः मूलभूतसेवा प्रदानं प्रति ध्यानं दातव्यम् इति असौ अवदत्। सा तेभ्यः जनेभ्यः गौरवं सम्मानं च प्रदास्यति इति अपेक्षा अविहा एव।
उत्तराखण्डस्य सिल्क्यारा क्षेत्रीयायां सुरंगायां बद्धानां श्रमिकाणां निष्कासनाय प्रशासनं सर्वविधं कार्यं समाचरति। शनिवासरे आयोजितायाम् उच्चस्तरीयसभायां प्रविधिपरामर्शविशेषस्य आधारेण विविधविकल्पानां विषये विचारः जातः। एतेषां पञ्चविकल्पानाम् अतिरिक्तं खाद्यसहायतार्थं व्यवस्थाः उपकल्प्यन्ते। एतदर्थं सर्वे वरिष्ठाधिकारिणः नियोजिताः सन्ति। उद्धारकार्याणां कृते यत् किमपि सम्भवं तत् कर्तव्यम् इति तावत् प्रशासनेन स्पष्टनिर्देशाः सन्ति दत्ताः। विकसित भारत संकल्प यात्रान्तर्गतं बिहारराज्यस्य कैमूर जनपदस्य लोहरा दुग्धा ग्रामयोः कार्यक्रमः आयोजितः। ग्रामवासिभिः विकसित भारत संकल्प यात्रा रथस्य पूर्णोत्साहेन स्वागतं विहितम्। कार्यक्रमे जनेभ्यः विभिन्न प्राशासनिक योजनानां सूचनाः प्रदत्ताः। एतस्मिन् अवसरे तत्रोपस्थिताः जनाः भारतं 47-उत्तर-2000 यावत् आत्मनिर्भर विकसित राष्ट्ररूपेण निर्मातुं शपथं स्वीकृतवन्तः। अद्य विश्व शौचालय दिवसः अस्ति। एतस्मिन् वर्षे विश्व शौचालय दिवसस्य विषयः अस्ति त्वरित परिवर्तनम् इति। एतच्च स्वच्छतां प्रति स्वास्थ्यं प्रति जागरूकतां संदिशति। 14-2000 वर्षे प्रधानमन्त्री नरेन्द्र मोदी रक्तदुर्गस्य प्राचीरात् स्वच्छ भारताभियानम् आरब्धवान् आसीत्। एतस्मिन् क्रमे प्रशासनेन ODF इत्यभियानम् आरब्धं। शनैः अभियानमेतत् जनान्दोलनमेव जातम्। आस्थायाः चतुर्दिवसीय सूर्यषष्ठी महापर्व बिहारे जनैः श्रद्धं भक्तिभावनया च आचर्यमाणम् अस्ति। शनिवासरे अर्थात् ह्यः व्रतिभिः खडना इत्यस्य अनुष्ठानेन सह भगवते भास्कराय नैवेद्यं समर्पितम्। इतः परं सूर्यषष्ठीव्रतिनः 36 होरात्मकं निर्जलव्रतं धारयितुं सिद्धाः। अद्य सायम् अस्ताचलगामि सूर्याय प्रथमार्घ्यम् अर्पयिष्यते। ततः सोमवासरे प्रातःकाले सूर्योदये सति आदित्याय अर्घ्यार्पणेन सहैव अस्य महापर्वणः समापनं जायेत। षष्ठीगीतैः सम्पूर्णवातावरणं तावत् भक्तिभावसम्भृतं सत् गुञ्जायमानमस्ति। अचिरादेव श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये आन्तरिक गुणवत्ता प्रकोष्ठीया एकदिवसीया कार्यशाला समायोजिता जाता। अत्र पद्मश्रीः चमुकृष्ण शास्त्री सर्वान् आचार्यान् संसूचयन् अकथयत् यत् अस्माभिः शास्त्रसंरक्षणेन साकम् अन्यक्षेत्रेषु अपि संस्कृतज्ञानं प्रसार्य अवसरसर्जनायै अन्यक्षेत्रेषु अपि हस्तक्षेपपरः च प्रयत्नः कर्तव्यः इति। तत्र न्यायशास्त्रस्य धर्मशास्त्रस्य लॉ इत्येतेन विषयेण साकं योगस्य आयुर्वेदस्य च चिकित्साक्षेत्रे अवसरसर्जनायै प्रयत्नः विधेयः। एतद्द्वारा एव भारतीयज्ञानप्रणाली भारतीयभाषा च आधिक्येन प्रवर्धेताम् इति विचारः जातः। एतादृशेषु विषयेषु अस्माकं छात्राणाम् अवसरकल्पनादृष्ट्या प्रयत्नः करणीयः। प्रत्येकक्षेत्रे संस्कृतछात्राः यथा प्रविशेयुः तथा सज्जता कारणीया। किं वा सर्वेषु क्षेत्रेषु संस्कृतछात्राणां प्रवेशः भवेत् तदर्थं सज्जतादायित्वम् अस्माभिः निर्वोढव्यम्। एवं कार्यक्रमः यथोद्देश्यं सम्पन्नतां गतः। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणं भवद्भिः सद्यः एव नाम एतस्मात् वार्ताप्रसारणात् परमेव प्रातः 7:30 द्रष्टुं शक्येत। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।